प्रिय भक्तों, शनिवार का दिन शनिदेव को समर्पित होता है और जो भी भक्त शनिवार के दिन शनिदेव की सच्चे मन से पूजा अर्चना एवं उनके मंत्रों का जाप या श्रवण करता है, उस व्यक्ति के ऊपर शनिदेव की कृपा सदा सदा के लिए बनी रहती है। कहा जाता है कि जिन भक्तों पर शनिदेव का आशीर्वाद प्राप्त हो जाता है वह रंक से भी राजा बन जाता है और उसके जीवन के सारे कष्ट व दुख दर्द दूर हो जाते हैं। प्रिय भक्तों, आज हम आपको शनिदेव का एक ऐसा ही चमत्कारी मंत्र बताने जा रहे हैं जिसका 108 बार जाप या श्रवण करने मात्र से ही आपके परिवार व आपकी संतान पर कभी भी किसी प्रकार का संकट नहीं आएगा। साथ ही इस मंत्र के प्रभाव से शनि दोषों से भी मुक्ति मिलती है और भक्तों पर शनिदेव की कृपा हमेशा हमेशा के लिए बनी रहती है। मन चाहा फल व वर प्राप्त होता है। माता पिता एवं बच्चों का स्वास्थ्य हमेशा ठीक बना रहता है। घर के सभी आपसी कलेश हमेशा के लिए मिट जाते हैं। व्यवसाय से लेकर छोटे बड़े हर कारोबार में वृद्धि होगी। शनिदेव सिर्फ खुश ना होकर अपने भक्तों की सभी प्रकार की मनोकामनाएं भी पूरी करते हैं। बस आपको इस मंत्र का 108 बार जाप करना है। आप इस मंत्र का 108 बार जाप करते ही भगवान शनिदेव आप पर अपनी कृपा दृष्टि बरसा देंगे और आपके सभी बिगड़ते हुए कार्य भी बनने लग जाएंगे। साथ ही धन का ऐसा भंडार लगेगा कि जीवन भर भी समाप्त नहीं होगा। बस आपको इस मंत्र का 108 बार जाप करना है। यदि किसी कारणवश आप इस मंत्र का जाप करने में असमर्थ हैं तो आप इस मंत्र को अपने घर या दुकान पर मोबाइल फ़ोन पर चलाकर 108 बार पूरा श्रवण करें। साथ ही प्रिय भक्तों, यदि आप शनिदेव का आशीर्वाद अपने ऊपर, अपने संपूर्ण परिवार के ऊपर पाना चाहते हैं तो हमारे इस वीडियो को एक दिल से लाइक करके हमारे चैनल संस्कारी सीनू को सब्सक्राइब करके कमेंट में जय शनिदेव अवश्य लिखें, जिससे शनिदेव के चरणों में आप सभी भक्तों की हाजिरी लग जाएगी। तो प्रिय भक्तों, मंत्र कुछ इस प्रकार है। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं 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 नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जलं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं नमामि शनैश्वरम्। ॐ नीलाञ्जनं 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 समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं। नमामि शनैश्वरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुद्भूतं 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 नमामि शनैश्वरम्।